यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते। तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलाविद्यारहस्यकम्। सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिवारणम्। सर्वशत्रुसमूहघ्नं सङ्ग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं। रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं। ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं मातृकावेष्टितं वर्म भैरवानननिर्गतं। ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मलोकपितामहः। विष्णुर्नारायणो देवी रणे दैत्यां जिष्यति। शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः। ओषधीशः शशिदेवी शिवोऽहं भैरवेश्वरः। मन्त्रात्मकं परं वर्म सवितुः सारमुत्तमम्। यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः। बहुनोक्तेन किं देवी कवचस्य धारणात् इह लक्ष्मीधनारोग्या वृद्धिर्भवति नान्यथा। परत्रा परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलाविद्यामयस्य च। वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः। गायत्र्यं छन्द इत्युक्षं देवता सविता स्मृतः। अथ सूर्यकवचम्। ॐ अं आं इं ऐं शिरः पातु। ॐ सूर्यो मन्त्रविग्रह। ॐ ॐ रुं रूं ललाटं मेह्रं रविः पातु चिन्मयः। लुं लूं ऐं ऐं पातु नेत्रे हिं ममारुणसारथिः। ॐ औं आं अः श्रुति पातु सः सर्वजगदीश्वरः। कं खं गं घं पातु गण्डौ सों सुरः सुरपूजितः। चं छं जं झं च नासं मे पातु मार्म आर्यमप्रभुः। टं ठं डं ढं मुखं पायात् यं योगीश्वरपूजितः। तं थं दं धं गलं पातु नां नारायणवल्लभः। पं फं बं भं मम स्कन्दौ पातु मम महसां निधिः। यं रं लं वं भुजौ पातु मूलांसकनायकः। शं शं सं हं पातु वक्षो मूलमन्त्रमयो ध्रुवः। लं क्षः कुक्षिं सदा पातु ग्रहतो दिनेश्वरः। जं ज्ञं णं नं मं मे पातु पृष्ठं दिवसनायकः। अं आं इं ईं उं ऊं रुं रूं नाभिं पातु तमोपहः। लुं लूं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्याघ्रहेश्वरः। कं खं गं घं चं छं जं झं कटिं भानुर्ममावतु। टं ठं डं ढं तं थं दं धं जानुभास्वान् ममावतु। पं फं बं भं यं रं लं वं जङ्गे मे व्याद्विभाकरः। शं शं सं हं लं क्षः पातु मूलं पादौ त्रयीतनुः। जं ज्ञं णं नं मां मे पातु सविता सकलं वपुः। सोमः पूर्वे च मां पातु भौमाग्नौ मां सदावतु। बुधो मां दक्षिणे पातु नैऋत्या गुरुरेव मां। पश्चिमे मां सितः पातु वायुव्यां मां शनैश्चरः। उत्तरे मां तमः पायदैशान्यं मां शिखितधा। सायं वेदः प्रियः पातु निशिते विस्फुरापतिः। सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः। रणे राजकुले द्यूते विदाते शत्रुसङ्कटे। सङ्गामे च ज्वरे रोगी पातु मां सविता प्रभुः। ॐ ॐ ॐ उत ॐ उ औं ह स म यः सूरोऽवतान्मां भयात्। ह्रं ह्रीं ह्रूं ह ह हसौ हसहासः। हंसोऽवतात् सर्वतः। सः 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 स नृपध्वनचराचौरध्राणात् सङ्कटात्। पायन्मानं कुलानायकोऽपि सविता। ॐ ह्रीं ह सौं सर्वदा। द्रां द्रीं द्रूं दधनं तदा च तरणिर्बां भैर्भयाद्भास्करो। रां रीं रूं रुरुरुं रविर्ज्वरभयात् कुष्ठाश्चाशूलमयात्। अं अं आं विविविं महामयभयं मां पातु माताण्डको। मूलव्याप्ततसो सदावतो परं हंसः सहस्रांशुमान्। अत फलश्रुतिः। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेवरहस्यं च मातृकामन्त्रवेष्टितं। महारोगभयघ्नं च पापाघ्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे। लिखित्वा रविवारे तु तिष्ये जन्मभे प्रिये। अष्टगन्धेन दिव्येन सुधाक्षिरेण पार्वती अर्कक्षिरेण पुण्येन भूर्णत्वचि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये। श्वेतसूत्रेण रक्तेन श्यामेनावेष्टयेत्कुटीं सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे। रणिरिपुं जयेद्देवी वादे सदसि जोष्यति। राजमान्यो भवे नित्यं सर्वतेजोमयो भवेत्। कण्ठास्था पुत्रदा देवी कुक्षिस्था रोगनाशिनी शिरस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धिनी वन्द्या वा काकवन्द्या वा मृतवात्सा च मयाङ्गना। कण्ठे सा धारये नित्यं बहुपुत्रा प्रजायये। यस्य देहि भवे नित्यं गुटिकैषा महेश्वरी। महस्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः। त्रिकालं यः पठे नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत्। अज्ञात्वा कवचं देवी पूजयेत् यस्तयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं। शतावर्तं पठेद्वर्मा सप्ताम्यं रविवासरे अर्दितो देवी मुच्यते नात्र संशयः। निरोगो यः पठेद्वर्मा दरिद्रो वज्रपञ्जरं लक्ष्मीवां जयते देवी सत्यः सूर्यप्रसादतः। भक्त्या यः प्रपठेद्देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहं ते मुक्तिमाप्नुयात्। इति श्री रुद्रयमूले तन्त्रे श्रीदेवीरहस्ये वज्रपञ्जराख्या सूर्यकवच निरूपणम्।